श्रियमामृतादो एतेदात्रमैनं भागमचन्द्रे तान्यज्ञससाः मुतवे स्वाहा अन्येनाप्यासमुद्राव्यमुतिर्मे पायि सदा शिवो हरि योषधीषु रुद्राय नमः आविर्गीर्भे यदतो नमः कामच्च मे सौमनश्च मे भद्रञ्च मे श्रेयश्च मे यशश्च मे भगच्च मे द्रविणञ्च मे इन्द्राज मे दत्ताज मे च मे सीरञ्च मे लयच्च मरुतञ्च मे क्ष्मेञ्च मे नामयच्च मे जीवादुच्च मे दीर्घायुच्च मे नमित्रञ्च मे भयञ्च मे सुगञ्च मे सेनञ्च मे एकादश मे त्रयोदश मे पञ्चदश मे सप्तदश मे नवविगुञ्चच्च मे त्रयोविगुञ्चच्च मे पञ्चविगुञ्चच्च मे सप्तविगुञ्चच्च मे नवविगुञ्चच्च मे एकादिगुञ्चच्च मूर्धादिवृष्ण्याख्यान्त्ययनश्च भुवनश्च भुवनादिपतिश्च आवृणीमहे गातुं यज्ञाय गातुं यज्ञपतये दैवी स्वस्तिरस्तु नः स्वस्तिर्मानुषेभ्यः ऊर्ध्वं दिगातु भेषजं शं नो अस्तु द्विपदे चं चतुष्पदे ॐ शान्ति शान्ति शान्तिः सहस्रशीर्षा पुरुषः सहस्राक्षः सहस्रपादो स भूमिं विश्वतो भूत्वा अत्यतिष्ठद्दशाङ्गुलं पुरुष ये वेदगुं सर्वं यद्भूतं यच्छभव्यं उदामृतत्वशेषानः यदन्येनातिरोहति एतावानस्य महिमा अतो जायागुः स पूरुषः पादोऽस्य विश्वभूतानि त्रिपादस्यामृतं दिवि त्रिपादोर्ध्व उदयत्पुरुषः पादोऽस्येह भवात् पुनः ततो विश्वं जग्रामतो शासनानशने अपि तस्मात् विराट जायत विराजो अधिपूरुषः तजातो अत्यरिच्यता तस्समिदः कृताः देवा यद्यज्ञं तन्वानाः नं पुरुषं पशुं तं यज्ञं बर्हिषि प्रोक्षन्न पुरुषं जातमग्रतः तेन देवा यजन्त साढ्यरसयच्च ये तस्माज्जज्ञा सर्वहुतः न सस्सामानि जिग्गिरे चन्द्रावयः एके चोपयादता गावो हजिग्गिरे तस्मादो ज्ञाता जावयः यत्पुरुषं वेदतुः कथिता विकल्पयन् मुखं किमजातः चक्षो सूर्यो अजायत मुखादीन्द्रच्चाग्निश्च प्राणात्मा भूमिर्देशस्य श्रोत्रादो वेद्यते यज्ञेन यज्ञमयजन्त देवाः तानि धर्माणि प्रथमान्यासन् तेहनाकं महिमानसदन्ते तत्पुरुषस्य विश्वमाजानमग्रे वेदाहमेतं पुरुषं महान्तं आदित्यवर्णं तमसस्वरस्तात् सर्वान् विद्वानमृतयः भवति नान्यः देवेभ्यो जातः नमो ऋषाय ब्राह्मये ऋचं ब्राह्मं जनयन्तः देवा अग्रे तदब्रुवन् यस्तैवं ब्राह्मणो विद्यातो तस्य देवा असन्वसे ईच्यते लक्ष्मी च पत्नौ अहोरात्रे पार्श्वे नक्षत्राणि ऋषेभ्यः ऊर्ध्वं दिगातु भेषजं शं नो अस्तु द्विपदे चं चतुष्पदे ॐ शान्ति शान्ति शान्तिः देवाय त्र्यम्बकाय त्रिपुरान्तकाय त्रिकाग्निकालाय कालाग्निरुद्राय वामदेवाय नमो ज्येष्ठाय नमो श्रेष्ठाय नमो रुद्राय नमः कालाय नमः कलविकरणाय नमो बलविकरणाय नमो बलप्रमदनाय नमो नमः सर्वभूतपदमानन्मनाय नमः अघोरेभ्यो दघोरेभ्यो घोरघोरतरेभ्यः सर्वे ईशान सर्वविद्यानाम् ईश्वरः सर्वभूतानां ब्रह्माधिपति ब्रह्मणोऽधिपति ब्रह्म शिवो मे अस्तु सदा शिवो शिवकेशवदेवताभ्यो नमो नमः एकादशि पर्वकाले वयादि पञ्चामृतभिषेकन स्नानानन्तरेण शुद्धोदक